नमस्सर्वेभ्यः। मन्ये मम शब्दः श्रूयमाणः स्यात् भवद्भिः। फलकं दर्शयामि। हा, मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। नमस्सर्वेभ्यः भवद्भ्यः। अस्माभिः गते पाठे यद् पठितं तद् एकवारं स्मरामः। वयम् अमरकोशः इत्याख्यस्य कोशग्रन्थस्य प्रथमं काण्डं प्रथमे काण्डेऽपि प्रथमं स्वर्गवर्गं पठन्तः स्मः अस्माकं क्रमे। अत्र तावत् दशमः पाठः गतपाठः प्रवृत्तः अभूत्। आम्, अस्मिन् दशमे पाठे तत्र देवयोनीनां विषये अस्माभिः चर्चा क्रियमाणा आसीत्। तत्र कश्चन श्लोकः विद्याधराप्सरसो यक्ष रक्षो गन्धर्वकिन्नराः पिशाचो गुह्यकः सिद्धो भूतोऽमि क्षन्तु, भूतोऽमि देवयोनयः। क्षन्तव्यम्। एतत् तत्र कतिपये शब्दाः अस्माभिः विचारिताः। तेषां व्युत्पत्तिप्रकारः चिन्तितः। विशेषेण अप्सरस् इति शब्दविषये अपि चर्चा जाता। अप्सरस् विषये काचित् प्रश्नोत्तरी समूहे अपि प्रवृत्ता आसीत्। रजनीश महोदयेन अत्र किञ्चित् केचन प्रश्नाः स्थापिताः। तत्र किञ्चित् इतोपि उक्त्वा अहम् अग्रे गच्छामि। हा, एषः बहुवचने अस्ति खलु इति शब्दः। सत्यम्, अमरकोशे अन्यत्र एषः शब्दः नित्यबहुवचनान्तः उक्तः वर्तते। परन्तु मया तत्र पाणिनीयशास्त्रस्य प्रमाणमपि दत्तमासीत्। तत्र पाणिनीयं नाम तत्र उणादिषु अ, आम्, तत्र अप्सराः स्त्रियाम् इति तत्र सूत्रं पुरस्कृत्य, लिङ्गानुशासनस्य सूत्रं पुरस्कृत्य तत्र उक्तमासीत्। सूत्रे एकवचनान्ततया निर्देशः दृश्यते अप्सराः स्त्रियां कुत्र तत्र लिङ्गानुशासने। परन्तु एषः शब्दः वस्तुतः आधिक्येन बहुवचने श्रूयते, तत् सत्यं। परन्तु अस्य एकवचनत्वमपि श्रूयते। अत एव तत्र सिद्धान्तकौमुदीकारेण वृत्तौ लिखितं प्रायेण अयं बहुवचनान्तः। नाम एष शब्दः प्रायेण नाम प्रायशः नाम आधिक्येन। तर्हि यदि सर्वात्मना वाङ्मये एषः बहुवचनान्तः एव प्रयुक्तः स्यात् तर्हि प्राय इति शब्दस्य प्रयोगः एव न करणीयः स्यात्। तेन ज्ञायते यत् क्वचित् एकवचने अपि अस्य प्रयोगः अस्ति इति। तत्र एकवचनेपि प्रयोगाः दृश्यन्ते, बहुवचनेपि दृश्यन्ते। तेषां प्रयोगाणाम् अपि अस्माभिः समीक्षणं कृतं। तत्सर्वम् अस्माभिः विचारितम् आसीत्। अस्तु, मान्यः अग्रिमः तावत् इदानीम् एकादशः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र विद्याधर अप्सरा अप्सरस् यक्ष रक्षस् गन्धर्व किन्नर एते शब्दाः अस्माभिः चर्चिताः। षट् शब्दाः चर्चिताः। आम्, इदानीम् अग्रिमा देवयोनिः पिशाचः, तदनन्तरं गुह्यकः, तदनन्तरं सिद्धः, तदनन्तरं भूतः। एते एताः चतस्रः देवयोन्यः अन्याः याः वर्तन्ते तासां विषये इदानीम् अस्माभिः चर्चा करणीया वर्तते। अहं फलकं भवतां पुरतः अत्र दर्शयामि। आम्।
बुद्धादीनां विषये अस्ति विद्याधरोत्सरसो एकक्षणम् अहमत्र आ, एतत् स्वीकृत्य आगच्छामि सम्यक् पिशाच शब्दविषये इदानीं चर्चा करणीया अस्ति अ, आम् अत्र पश्यन्तु पिशितम् अश्नाति इति पिशाचः अत्र पश्यन्तः सन्ति खलु अत्र पश्यन्तु एतत् PDF मया यत् शेर् कृतमस्ति तत् दृश्यमानमस्ति खलु मान्यः आं महोदय। समीचीनं तर्हि तत्र किमुच्यते पिशितम् अश्नाति तर्हि पिशितशब्दस्य कः अर्थः अश्नाति इति च शब्दस्य कः अर्थः इत्यत्र काचित् दृष्टिः अस्माभिः करणीया आम् पिशितं भवति मांसं मांसभक्षणं मानवस्य कार्यं नास्ति एतेन एतेन ज्ञायते क्षन्तव्यः यदि भवत्सु केऽपि मांसभक्षिणः स्युः परन्तु यद्यपि न स्युः इति अहं चिन्तयामि भवन्तः सर्वेपि सुसंस्कृतज्ञाः परन्तु संस्कृतज्ञाः मांसभक्षिणः न भवन्ति इति नास्ति कदाचित् तु मम परिचये तु तादृशाः अपि संस्कृतज्ञाः प्रकाण्डपण्डिताः सन्ति ये असामान्यरीत्या मांसभक्षणं कुर्वन्ति प्रायः तादृशः प्राणिलोके न स्यात् यत् तैः न भुज्यते गौः वा अन्यो वा कुक्कुटो वा सर्वं खादन्ति अस्तु तर्हि अतएव अहं बहुधा अपि वदामि संस्कृतज्ञानं संस्कृतभाषायां दक्षता प्राप्तिः एतत् चित्तशुद्धेः क्राइटेरिया न भवति यतः संस्कृते विद्वान् पण्डितः चतुर्वेदज्ञः तु रावणः अपि आसीत् अतः आम् तत् सत्यं यत् संस्कृतभाषायां या विद्या निबद्धा अस्ति तस्याः विद्यायाः यदि केनचन आचरणं क्रियते तर्हि तत् बहु उत्तमं भवति विषयः अस्ति आचरणस्य संस्कृतभाषा ज्ञानार्जनेन संस्कृते पाण्डित्यसम्पादनेन शब्दज्ञानेन शब्दस्य भौतिकस्वरूपं ज्ञातम् इति एतावता एव पर्याप्तं नास्ति अस्तु प्रकृतम् अनुसरामः पिशितम् अश्नाति नाम मांसं खादति यः सः पिशाचः भवति तत्र पिशित इति उपपदे आशा भोजने इति धातोः कर्मण्यण इत्यनेन अण् इति प्रत्ययः भवति एतस्य किञ्चिदहमत्र रूपसिद्धिं दर्शयामि मान्यः किञ्चित् विलिख्य भवतां स्पष्टता भविष्यति पश्यन्तु एकक्षणं पिशित इति उपपदे अश धातोः अण् इति प्रत्ययः भवति यथा कुम्भं करोति इति कुम्भकारः इति सिद्धं भवति खलु तद्वत् पिशितम् अश्नाति इति पिशाचः भवति इति अस्मिन् अर्थे पिशित इति कर्मोपपदे सति अश् भक्षणार्थकः धातुः भवति प्रातराशः इत्यादिषु श्रूयते खलु आशशब्दः सः अनेन अशधातुना एव सिद्धः वर्तते समीचीनम् अण् परन्तु कथम् इतः अग्रे पिशाच इति रूपं लभ्येत एतावता प्रकृतिप्रत्ययविभागः एषः यः कृतः एतेन प्रकृतिप्रत्ययविभागेन तु तर्हि पिशिताश इति भवेत् खलु नाम अणि परतः अत उपधायाः इत्यनेन वृद्धिः स्यात् अकारस्य स्थाने आकारः स्यात् तर्हि पिशित आश पिशिताश इति स्यात् पिशाच इति कथं सिद्ध्यति तर्हि तत्र उच्यते अत्र ग्रन्थकारः पश्यन्तु अत्र किं कथयति व्याख्याकारः अस्माकं साहाय्यार्थम् एकं क्लू ददाति तद् अस्माभिः ग्राह्यं तद् गृहीत्वा एव अत्र विमर्शः करिष्यते पश्यन्तु किं कथयति हा, कुत्र गतम् अत्र पश्यन्तु पृषोदरादिः मध्यतालव्यः अर्थात्
कोऽयं वृषोदरादिः अस्य कोऽर्थः इति चेत् एतत् एकं सूत्रम् अस्ति। किं सूत्रम् अस्ति तस्य दर्शनं किञ्चित् कारयामि। वृषोदरादीनि यथोपदिष्टम् इति अस्ति, पश्यन्तु। वृषोदरादीनि वृषोदरादीनि यथोपदिष्टम् इति अस्ति। कः अस्य अर्थः? वृषोदरप्रकाराणि शिष्टैः यथोच्चारितानि तथैव साधूनि स्युः। नाम वृषोदरादिगणः एकः पाणिनिना कृतः अस्ति। तस्मिन् गणे तादृशाः शब्दाः निवेशनीयाः येषां शब्दानां रूपसिद्धिः सूत्रकारेण साक्षात् सूत्रैः न उक्ता वर्तते। किञ्चित् उक्ता अस्ति, किञ्चित् नापि उक्ता अस्ति इति अभिप्रायः। तर्हि वृषोदरादिगणे ते शब्दाः पठनीयाः, तेषां साधुत्वं प्रतिपादनीयम् इति विशिष्टा काचित् व्यवस्था अस्ति। तर्हि अत्र भवन्तः पश्यन्तु, पिशाचशब्दः अपि क्षन्तव्यम्, पिशाचशब्दः अपि वृषोदरादिगणे अन्तर्भाव्यते। यद्यपि भवन्तः यदि गणपाठं पश्यन्ति तर्हि गणपाठे पिशाचशब्दः नापि लभ्यते। पश्यन्तु अत्र क्षन्तव्यं, वृषोदरादिगणं दर्शयामि। वृषोदरादीनि क्षन्तव्यम्, अत्र मूर्धन्यापेक्षितम्। वृषोदरादीनि एकक्षणं, वृषोदरादिगणं पश्यामि। अत्र पश्यन्तु, अत्र यद्यपि केचन एव श्लोकाः सन्ति, शब्दाः सन्ति, वृषोदर, वृषोत्थान, बलाहक, जीमूत, श्मशान, उलूखल, पिशाच, बृसि, मयूर। तर्हि पिशाचशब्दः, पिशाचशब्दः अस्ति क्षन्तव्यः, पिशाचशब्दः अस्ति। मया एतत् किमर्थम् उक्तं नाम, एतादृशाः अन्येपि बहवः शब्दाः सन्ति ये शब्दाः वृषोदरादिगणे साक्षात् न दृश्यन्ते, परन्तु अत्र तेषाम् अन्तर्भावः क्रियते। नाम एषः अपि आकृतिगणः भवति। तादृशाः शब्दाः बहवः अग्रे आगमिष्यन्ति, तेषां विषये वयं चर्चां करिष्यामः। अस्तु, तर्हि पिशाचशब्दः अत्र साक्षात् दृष्टः एव अस्ति अस्माभिः। तर्हि वृषोदरादिगणे अस्य अन्तर्भावकारणात् किं किं कार्यं भवति तत् अहं दर्शयामि। पश्यन्तु, अत्र किं भवति इति चेत् अ, आ, पिशाच इति साधनीयं खलु। तर्हि अत्र वृषोदरादिगणे पाठसामर्थ्यात् अश् इति अस्ति खलु, एतस्य स्थाने शाच आदेशः जायते। शाच, अणः तथैव तिष्ठति। अपि च पिशित इति शब्दे शीत इति यः भागः अस्ति तस्य लोपः भवति। एतत् कार्यद्वयम् अवधानेन पश्यन्तु। अश इति एतस्य धातोः स्थाने शाच इति आदेशः, पिशित इत्यस्य च शीत इति भागस्य लोपः, केवलं पि इत्यस्य एव शेषः। एतत् कार्यद्वयं सूत्रकारेण पाणिनिना केनापि सूत्रेण न उक्तम् अस्ति। कर्मण्येन इति तु उक्तम् अस्ति। पिशित शब्दस्यापि प्रकारान्तरेण सिद्धिः भवति मांसार्थे। तद् यदा आगमिष्यति अग्रे तदा द्रक्ष्यामः, तदा एव तस्य व्युत्पत्तिं कथयामः। पिशितम्, आमिषम्, एते शब्दाः मांसार्थे भवन्ति। तर्हि पिशितम् अश्नाति, एतावदर्थे तत्र पिशित इति उपपदे अशधातोः अणप्रत्ययः तु उक्तः अस्ति सूत्रकारेण, परन्तु अशधातोः शाच इति आदेशः, पिशित इत्यत्र शित इत्यस्य लोपः इति एतत् कार्यं साक्षात् सूत्रकारेण न उक्तम् अस्ति। एतादृशाः बहवः शब्दाः वाङ्मये सन्ति, येषां तत्र शब्दानां साधनाय सूत्रकारः तत्र वृषोदरादिगणस्य आश्रयं स्वीकरोति मान्यः। तर्हि अपि च वृषोदरादिगणे शिष्टैः प्रयुक्ताः शब्दाः अन्तर्भावयितुं शक्यन्ते। शिष्टैः अपि तादृशाः प्रयुक्ताः शब्दाः
ये शब्दाः सूत्रैः साक्षात् न सिद्धाः जायमानाः सन्ति, यथा पिशाच इति अस्ति। तर्हि शिष्टाः नाम के इत्यत्र अवश्यं काचित् दृष्टिः करणीया। तदर्थम् अहं किञ्चित् महाभाष्यग्रन्थे उक्तं शिष्टलक्षणं यदस्ति तत् भवतां पुरतः दर्शयामि। अत्र पश्यन्तु भवन्तः। अत्र कथयति। हम्म, हम्म। के पुनः शिष्टाः इति कश्चन विचारः महाभाष्ये कृतः वर्तते। पश्यन्तु, अत्र पश्यन्तु। कैः उपदिष्टानि नाम पृषोदरादीनि यथोपदिष्टानि, सूत्रस्य अर्थः कः अस्ति? यथोपदिष्टानि नाम यथा उपदेशः तेषां कृतः वर्तते शब्दानां, ते पृषोदरादिगणे पठनीयाः। तर्हि सः उपदेशः कैः कृतः अस्ति इति महाभाष्यकारः पूर्वं पृच्छति। तदा वदति शिष्टैः। तर्हि तत्र उच्यते के पुनः शिष्टाः, नाम शिष्टाः के भवन्ति? तर्हि तत्र उच्यते वैयाकरणाः शिष्टाः भवन्ति। वैयाकरणाः के भवन्ति? ये शास्त्रज्ञाः भवन्ति। हम्म? तर्हि तत्रापि अत्र महती चर्चा कृता अस्ति। अनन्तरं सः कथयति तत्र, नाम अस्मिन् आर्यावर्ते, अस्माकं भारतदेशस्य वैदिकं नाम किं भवति? आर्यावर्तम्। अस्मिन् आर्यावर्ते ये जनाः, तत्र आर्यावर्तः नाम कः इत्यपि तत्र परिधिं कथयति, नाम कियान् भागः आर्यावर्ते अन्तर्भूतः भवति तत्र कथयति। एतस्मिन् आर्यावर्ते आर्यनिवासे ये ब्राह्मणाः कुम्भीधान्याः अलोलुपाः अगृह्यमाणकारणाः किञ्चिदन्तरेण कस्याश्चित् विद्यायाः पारङ्गतास्तत्र भवन्तः शिष्टाः। नाम अस्मिन् आर्यावर्ते आर्यनिवासे आर्याणाम् अर्थात् श्रेष्ठानाम् एषः निवासः यः अस्ति, तत्र ये ब्राह्मणाः नाम वेदविद्यायाः अध्येतारः अध्यापयितारः कुम्भीधान्याः च ते अपरिग्रहपरकाः भवन्ति। योगदर्शने अपरिग्रह इति उक्तमस्ति खलु, नाम बहु न स्थापयन्ति स्वभक्षणाय। एकस्मिन् लघु मृत्पात्रे यावत् धान्यम् आगच्छति तावदेव ते सङ्कलयन्ति। बहु सङ्कलने पतित्वा स्वकीयं कालनाशं न कुर्वन्ति। सामान्यतया किञ्चिदिव तत्र अ, सञ्चयं कृत्वा परोपकाररताः एव भवन्ति। अलोलुपाः, तेषु लौलुप्यं न भवति, मया एतत् प्राप्तव्यं तत् प्राप्तव्यं तदपि भवतु इति न भवति। अगृह्यमाणकारणाः नाम ते निस्वार्थभावेन किञ्चिदन्तरेण कस्याश्चित् विद्यायाः पारङ्गताः भवन्ति। नाम कस्याश्चित् विद्यायाः ते अप्रतिहत अनितरसाधारणवन्तः भवन्ति। तादृशाः पाणिनिकात्यायन पतञ्जलि कणादकपिलजैमिनि सदृशाः मुनयः ऋषयः शिष्टाः भवन्ति। तैः एतादृशाः प्रयोगाः यदि कृताः सन्ति तर्हि तान् प्रयोगान् भवन्तः आनीय मम पृषोदरादिगणे स्थापयन्ति। तत्र तेषां तत्र स्थापनेन कथञ्चित् तेषां साधनाय याः ये उपायाः अपेक्षिताः सन्ति ते तान् उपायान् भवन्तः कर्तुं शक्नुवन्ति इति सूत्रकारेण भगवता पाणिनिना अस्माकं कृते काचित् किञ्चन सौकर्यं प्रदत्तम् अस्ति। यद्यपि सूत्रकारेण तु महान् प्रयासः कृतः, सर्वेपि शब्दाः व्युत्पादिताः स्युः, सर्वेषामपि शब्दानां व्युत्पादनं कृतं स्यात् इति महतः योगबलस्य प्रयोगः सूत्रकारेण कृतः अस्ति। तथापि एतादृशी व्यवस्था अस्माकं कृते ज्ञापयति यत् पाणिनेः अपि अ, सामर्थ्यस्य काचित् सीमा आसीत्। यद्यपि सः योगी महर्षिः अस्माकम् अपेक्षया बहु अग्रे, परन्तु सः अपि तत्र उक्तवान् यत् बहवः शब्दाः तादृशाः सन्ति ये शिष्टैः प्रयुक्ताः सन्ति, तेषाम् अत्र मम अस्मिन् गणे अन्तर्भावं कुर्वन्तु। यथा अपेक्षा अस्ति तथा तत्र भवन्तः कार्यं कुर्वन्तु। यथा पिशाचशब्दः साधनीयः अस्ति, तत्र प्रसिद्धार्थः तु दृश्यते, आम् मांसं यः खादति सः पिशाचः भवति इति, परन्तु तत्र मांसार्थे पिशितशब्दः स्वीकरणीयः, अशधातुः स्वीकरणीयः। तर्हि कथम् अग्रिमं कार्यं? तर्हि भवन्तः तत्र स्वतन्त्राः सन्ति। अशस्थाने शाच आदेशं कुर्वन्तु, पिशित इति शब्दस्य शित इति भागस्य लोपं कुर्वन्तु। पिशाचशब्दः कथञ्चित् साधनीयः भवद्भिः, क्लेशः एव नास्ति, यतः सः शब्दः
वाङ्मये शिष्टैः प्रयुक्तः अस्ति। अतः तत्र बहुविचारः न करणीयः, बहु तत्र आग्रहः न करणीयः यत् पाणिनिः एतस्य शब्दस्य विषये साक्षात् न कथयति, अतः एषः शब्दः अपाणिनीयः इति। न न न न न, मम अष्टाध्याय्याः अपेक्षया अपि शिष्टानां कृताः प्रयोगाः ये सन्ति तेषां महत्त्वम् अधिकम् अस्ति। मम अष्टाध्यायी तु एकः कश्चन लघु प्रयासः अस्ति इति। एवं सादरं शिष्टानां प्रति तत्र प्रणामभावम् आदरभावं च प्रकटयन् पाणिनिः एतद् अस्माकं कृते बोधयति। एवमेव भाष्यकारेण अपि उक्तम् अस्ति, शिष्टाः खलु यत्र प्रमाणं किमष्टाध्याय्या तत्र करिष्यते। शिष्टानां प्रयोगाः यत्र प्रमाणभूताः भवन्ति तत्र अष्टाध्याय्याः अपि वस्तुतः अपेक्षा न भवति। अष्टाध्यायी अपि तत्र किमपि कर्तुं न शक्नोति, ते शिष्टप्रयोगाः अत्र तथैव स्वीकरणीयः। एतेन अष्टाध्याय्याः महत्त्वं नास्ति इति नास्ति, निश्चयेन अस्ति, परन्तु अष्टाध्यायी एका कल्पना अस्ति, तस्याः कल्पनायाः अपि ऊर्ध्वं नित्यः शब्दराशिः तत्रापि शिष्टैः प्रयुक्तः। प्रथमः शिष्टः तु स्वयं वेदभगवान् भवति, यः स्वस्य परिचयं शब्दरूपेण ऋषीणाम् अन्तःकरणे कृतवान्। ते च ऋषयः शिष्टाः भवन्ति, ते सर्वेपि मूर्धन्याः आदरणीयाः, तेषां च प्रयोगः इत्थम् अस्माभिः साधनीयः भवति। अस्तु मान्यः, एतादृश शिष्टप्रयोगचर्चा अग्रे बहुधा असकृत आगमिष्यति। तत्र अहं लाघवेन स्मारयिष्यामि, यतः अत्र अस्मिन् विषये किञ्चित् विस्तरेण अहम् उक्तवान्। अग्रे एतेषां विषये इतोपि चर्चा भविष्यति मान्यः। नाम तत्र तत्र पृषोदरादित्वात् साधुः इति बहुत्र एतादृशानि वचनानि अग्रे आगमिष्यन्ति। तत्र यत्र आगमिष्यन्ति तत्र अस्माभिः एवं रीत्या व्याख्यानं पुरस्कृत्य अवगन्तव्यः विषयः। आम्, इदानीम् अग्रिमं शब्दं पश्यामः। पिशाचशब्दस्य विषये ज्ञातं, परन्तु आश्चर्यमेतत् पिशाचाः अपि देवयोनिषु एव अन्तर्भवन्ति हा? तत्र ऐतिह्यं मया गतपर्याये भवत्सु अपि पृष्टमासीत्। पश्यामः किमपि अत्र परस्परं चर्चया। यद्यपि देवाः भिन्नाः तत् सत्यं, देवयोनिः भिन्ना भवितुमर्हति तदपि सत्यं, परन्तु किमर्थम् एतेषां देवयोनिषु अन्तर्भावः इत्यत्र निश्चयेन कश्चन ऐतिह्यविचारः पौराणिकः विचारः स्यादेव। मम तत्र तावती गतिः नास्ति, तथापि भवतां साहाय्येन अथवा अग्रे कदाचित् ज्ञानोदयः स्यात्, पश्यामः। सद्यः तु शब्दस्य सामान्यार्थचर्चा व्याकरणं पुरस्कृत्य अस्माभिः क्रियमाणा अस्ति। अपरः शब्दः अस्ति गुह्यकः, देवयोनिषु एव अन्यतमः शब्दः। अस्मिन् विषये ग्रन्थकारः किं कथयति तदपि पश्यामः मान्यः। क्षणमेकम्, अत्र अस्ति, पश्यन्तु। गुहति, गुः संवरणे, संवरणं नाम रक्षणं। गुहति निधिं रक्षति इति तत्र गुह्यकः भवति। वयं गुह्यकशब्दस्य विषये अधुना चर्चां कुर्वन्तः स्मः। अस्तु, तर्हि कथयति, गुः संवरणे, ऊदित अस्ति एषः धातुः, ऊकारस्य इत् संज्ञा भवति, लोपः भवति। उदितकरणस्य विभिन्नानि प्रयोजनानि पाणिनीयशास्त्रे सन्ति। स्वरति सूति सूयति धूयूदितो वा इति विकल्पेन इडागमादिकम्। अस्तु, प्रकृते तु तावान् विचारः नास्ति। अग्रे कथयति, णुल्, णुल् इति प्रत्ययः अत्र भवति। णुल् त्रिचौ इत्यनेन कर्तृर्थे, नाम रक्षारूपिणी या क्रिया, तस्याः क्रियायाः कर्ता सः गुह्यकः भवति इति भावः। तर्हि अत्र गुह णुल्, णुलः वु इति अवशिष्यते, तस्य युवोरनाकौ इत्यनेन अकादेशः भवति। गुह अक गुहक, गुह अक इति स्थितिः जाता अस्ति। सम्यक्। इदानीं रूपं तु गुहकः इति नास्ति, रूपं तु अस्माकं कृते यदपेक्षितं तत्तु गुह्यकः इति अस्ति। तर्हि प्रकृते किं क्रियेत यत् गुह्यकः इति रूपं सिद्धं भवेत्? तदर्थम् अत्र पश्यन्तु मान्यः किं कथयति, पुनः स एव विषयः आगतः। पृषोदरादित्वात् यगागमः, अर्थात् अत्र पश्यन्तु,
गुह, गुह इति अवस्थायां, गुह इति हलन्तः अस्ति खलु, अक इति च अस्ति इति अवस्थायां, गुह अक इति अवस्थायाम् एषः कथयति यदागमः, नाम गुह इति धातोः यक् इति आगमः। कः आगमः भवति? यक् इति आगमः। यक् इत्यत्र ककारस्य इतसंज्ञा भवति, य एव अवशिष्यते। एषः कित् आगमः अस्ति इति कारणतः अत्र आद्यन्तौ टकितौ इति परिभाषया यस्य उक्तः, कस्य उक्तः? गुह इति धातोः उक्तः, तस्य अन्तावयवः भूत्वा तिष्ठति। अतः गुह य अक मेलनेन गुह्यकः विभक्तिकार्यं च कृत्वा गुह्यकः इति प्रयोगः अत्र सिद्धः भवति। तर्हि पश्यन्तु, एतादृशानि बहूनि कार्याणि सन्ति यानि साक्षात् सूत्रैः न उक्तानि सन्ति, अतः सर्वमपि सूत्रेणैव लभ्यते इति साक्षात् न लभ्यते, परोक्षत्वात् तु लभ्यते। परोक्षत्वात् नाम पृषोदरादिगणः अस्ति, एकः कल्पितः अस्ति, तस्मिन् गत्वा वयं यत्किमपि कुर्मः, परन्तु तत्र यत्किमपि इत्यस्य एतद् नाम नास्ति, एतद् अयम् अर्थः नास्ति यत् वयम् अपभ्रंशान् अपि शब्दान् पृषोदरादिगणे संस्थाप्य तेषां व्युत्पादनं कुर्यामः, न, तथा न। तदर्थमेव महर्षिणा पतञ्जलिना तत्र क्राइटेरिया उक्तं, शिष्टैः प्रयुक्तः कश्चन प्रयोगः सः स्यात्। शिष्टाः च के भवन्ति? यथा यथा लक्षणं महाभाष्ये शिष्टस्य अधुना मया दर्शितं भवतां कृते, तादृशं तु अस्मिन् कलियुगे दुर्लभं। कदाचिदेव कोऽपि शतकोटिजनेषु एकः वा द्वौ वा स्यातां तादृशाः, परन्तु तादृशाः न भवन्ति एव। अत्यल्पाः विरलाः एव तादृशाः भवन्ति। अस्तु, तर्हि अत्रापि पश्यन्तु, तर्हि यगागमः पृषोदरादित्वात् अस्माभिः दृष्टः। समीचीनम्। अग्रिमं पश्यामः शब्दम्। अग्रे अस्ति सिद्धः इति शब्दः। तदनन्तरम् अस्माभिः अ, द्रष्टव्यः भूतशब्दः इति। समीचीनं। तर्हि तत्र सिद्धशब्दविषये चर्चां कुर्मः। पश्यन्तु, असेधीत् इति सिद्धः, नाम साधितवान् इति यः सः सिद्धः। तर्हि पश्यन्तु, अत्र धातुः कः भवति? शिधु। असेधीत् इति लुङ्लकारः अस्ति मान्यः। शिधु इति धातुः लुङ्लकारः। शिधु हिंसा संराध्योः, संरा संरा हिंसार्थे संराध्यर्थे च, हिंसा सिद्धि च, संराद्धिः नाम सिद्धिः इति। तर्हि अत्र शिधु धातोः उकारस्य इतसंज्ञा भवति। धात्वादेः शस्सः इत्यनेन सूत्रेण षकारस्य स्थाने सकारादेशः भवति, सिद्ध इति अवशिष्यते। ततः अत्र कर्तृर्थे क्तप्रत्ययः भवति। गत्यर्था कर्मकश्लिशशीं स्था सवसजनरुहजीर्यतिभ्यश्च इति एकं सूत्रमस्ति तृतीयाध्याये। तेन कर्तृर्थे क्तप्रत्ययः भवति सिद्ध त। समीचीनं। सिद्धत इति अवस्थायां झषस्तथोर्धोधः इत्यनेन सूत्रेण तकारस्य धकारः भवति। सिद्धध, झलां झष् झषि इत्यनेन सूत्रेण पूर्वधकारस्य दकारः भवति। सिद्धध, सिद्ध इति रूपं सिद्धं भवति। ततः विभक्तिकार्ये कृते सिद्धः इति पदमपि सिद्धं भवति इति अस्ति अत्र विशेषः। नैव, एकक्षणम् एकक्षणम्। हाँ, एकः प्रकारः सम्यक् विचारितः। अपरः अपि कश्चन प्रकारः अस्ति अत्र। किं? सिद्धिः अस्य अस्ति इति वा विकल्पेन एतदपि उच्यते। एकक्षणं, कस्यचित् सन्देशः आगतः। सार्वधातुके यक्, नैव सा, भवान् गुह्यकविषये वदति। विजया हेथिराजन्, महोदय, भवान् सार्वधातुके यक् इति वदति खलु, परन्तु तदर्थं तु कश्चन सार्वधातुकप्रत्ययः परतः अपेक्षितः। गुह्यक इत्यत्र खलु वदन् अस्ति भवान्, भवान् वा भवती वा, विजयाजी प्रायः। भवती गुह्यक इत्यत्र, डॉक्टर विजयाजी शृण्वती अस्ति वा, शृण्वन् वा न ज्ञायते, अस्ति वा अत्र? अस्तु, स्यात् कदाचित्, अहं वदामि। तं सन्देशं भवन्तः अपि पश्यन्तः स्युः वा न ज्ञायते। आम्, अस्तु अस्तु, तर्हि श्रूयताम्।
सार्वधातुके यक् इत्यनेन यक् प्रत्ययः कदा भवति? सूत्रे उक्तमस्ति सार्वधातुके प्रत्यये परे। हम्म? गुह्यक इत्यत्र तु अस्माभिः णुल् प्रत्ययः कृतः गुह धातोः समीचीनं। णुल् प्रत्ययः सार्वधातुकसंज्ञां न भजते। सार्वधातुकसंज्ञा केन क्रियते? तिङ्क्षित् सार्वधातुकम्। णुल् न तु तिङ् अस्ति न च षित् अस्ति। समीचीनं। सम्यक्। सः तु आर्धधातुक तस्मात् न तिङ् भिन्नः षित् भिन्नश्च अवशिष्टः प्रत्ययः आर्धधातुकसंज्ञकः भवति खलु। अतः तस्य तु आर्धधातुकत्वम् अस्ति, सार्वधातुकत्वं नास्ति। सार्वधातुकत्वं नास्ति इति कारणातः सार्वधातुके यक् इत्यनेन यक् प्रत्ययः कर्तुं न शक्यते। अत एव कृशोदरादित्वात् निपातनतः एव अत्र यक् प्रत्ययः वक्तव्यः। अस्तु, प्रकृतम् आगच्छामः। मया भवतः सन्देशः विलम्बेन दृष्टः, अतः अस्तु। सिद्धविषये चर्चा जायमाना अस्ति। तत्र अपरः अपि कश्चन प्रकारः सूचितः, सिद्धिः अस्य अस्ति इति वा। सिद्धिशब्दः साधनीयः यदि तर्हि एषः एव धातुः स्वीकरणीयः। कः? शिधु। सिद्ध इति अवशिष्यते। अत्र स्त्रियां क्तिन् इत्यनेन क्तिन् प्रत्ययः भविष्यति भावार्थे। कुत्र? सिद्धिशब्दे। तर्हि सिद्ध क्तिन् सिद्धति सिद्धति जशस्तथोर्धोदः इत्यनेन पूर्वदत्ति इत्यस्य तकारस्य धकारः सिद्धति, जष्ट्वेन पूर्वधकारस्य दकारः सिद्धि, सिद्धि इति शब्दः सिद्धः भवति। सम्यक्। ततः एकं सूत्रम् अस्ति तद्धिते, अर्ष आदिभ्योच् अनेन सूत्रेण मतुबर्थे नाम तदस्यास्त्यस्मिन्निति इति अर्थे अच् प्रत्ययः भवति सिद्धिशब्दात्। सिद्धि अच्, सिद्धि अ। यस्य इति च इत्यनेन सिद्धि इत्यत्र विद्यमानस्य इकारस्य लोपः भवति। सिद्ध अ, सिद्ध। एवमपि सिद्धशब्दः सिद्धः भवति। प्रकारद्वयेन सिद्धशब्दः सिद्धः भवति इति अस्ति। सम्यक् मान्यः। सिद्धशब्दविषये चर्चा जाता। इदानीं देवयोनिषु अन्तिमं शब्दं पश्यामः वयं, भूतः इति। अत्र पश्यन्तु एकक्षणम्। अस्ति खलु? अत्र पश्यन्तु, भूतोमि देवयोनयः। अमी मतलब अमी अर्थात एते देवयोनयः। देवानां योनयः सन्ति नाम एते सर्वेपि देवयोनयः सन्ति। आम्, भूतशब्दविषये पश्यन्तु व्याख्याता कथं व्युत्पत्तिं करोति। भूतिरस्यास्ति नाम आदौ भूतिशब्दः साध्यते। अ, भू इति धातोः तत्र क्तिन् प्रत्ययः क्रियते भावार्थे। तस्मात् भूति इति शब्दः सिद्धः भवति। सम्यक्। तत्र भूति शब्दस्यापि बहवः अर्थाः भवन्ति। तत्र महादेवस्य अणिमाद्यष्टप्रकारवैभवम् इत्यपि उच्यते। अमरकोशे एव अग्रे वदिष्यते। नाम सिद्धिविशेषः यथा अ, तत्र अणिमा, अ, लघिमा इत्यादयः सन्ति खलु, सिद्धयः सन्ति खलु। तद्भूतिः इत्युच्यते। शंभुधृत भस्म अपि भूतिः भवति इत्यपि अस्ति। नाम शिवेन यः यत् भस्म ध्रियते, तदपि भूतिः भवति। एवं रीत्या तत्र अस्ति विषयः। आम्। ततः भूतिशब्दात् अत्रापि अर्ष आदिभ्योच् एते शब्दाः अर्षादिभ्योच् इत्यनेन अच् प्रत्ययः भवति। भूति अच् भूति अ कस्मिन् अर्थे? मतुबर्थे एव। भूतिः अस्य अस्ति अथवा भूतिः अस्मिन् अस्ति, सः भूतः भवति इति। अ, भूतशब्दः अपि बहुषु अर्थेषु अस्ति, तद् अग्रे आगमिष्यति। पञ्चमहाभूताः पञ्चभूताः एवं सन्ति खलु, तत्र भिन्नरीत्या व्युत्पत्तिः वक्ष्यते अग्रे। अत्र तु देवयोन्यर्थे एवं रीत्या व्युत्पत्तिः अस्माभिः कथनीया। भूति अच् यस्य चैतन्येन एकारस्य लोपः, भूत अभूत इति सिद्ध्यति। सम्यक्। अत्र कञ्चन विशेषं कथयति। एवं विद्याधरादयः दशदेवाः योनिः येषां ते देवयोनयः देवांशकाः इत्यर्थः। ओह, देवानामेव अंशभूताः एते भवन्ति इति अस्ति। तर्हि एतेन तु अयं तु विषयः स्पष्टः, साक्षात् देवाः न,
देवांशभूताः एते भवन्ति इति भावः। समीचीनं। तर्हि अस्मिन् विषये भवताम् अधुना कश्चन प्रश्नः अस्ति चेत् उपस्थापयन्तु मान्यः। अद्यतनपाठे अद्यतनविषये अग्रिमं श्लोकं वयम् अग्रिमे पाठे एव पठिष्यामः। तत्र दैत्यानां नामानि इतः परं चर्चितानि भविष्यन्ति। अद्यतनपाठम् अहम् अद्य एतावन्तमेव अत्र कर्तुम् इच्छामि। क्षन्तव्यः, अद्य ह्यः सूचनां दातुं विस्मृतवान् अहम् अद्यतनकक्षायाः कृते। अतः कार्यान्तरे व्यग्रः सन् भवत्सु एव केचन स्मारितवन्तः। अतः यद्यपि सिद्धतां कृत्वा तु पूर्वमेव स्थापितवान् आसं पाठनीयम् इति, परन्तु अग्रिमसप्ताहात् यथापूर्वं नियोजितरूपेण सूचनां दास्यामि। चिन्ता मास्तु महोदय। क्षम्यतां महोदय, विलम्बेन आगतवती। चिन्ता नास्ति, तत्र ममेव दोषः। अहं ह्यः सूचनां रिमैण्डर् दातुं न स्मृतवान् अहमेव। अतः अहमपि बहिः गतवती आसम्। अस्तु पुनः गृहम् आगत्य भवतः सन्देशः दृष्टवती। अस्तु, चिन्ता नास्ति मान्य। अत्र देवयोनयः, ते देवाः न, मनुष्याः अपि न, परन्तु तेषां अ, देवानां कारणेन एव प्रोडक्शन् अभवत् इति वा? इत्येव वक्तव्यम्। अपि च विशेषेण ऐतिह्यम् अत्र द्रष्टव्यं। नाम इदानीं यैः पुराणानि अधीतानि भवन्ति खलु, पुराणकथाः अथवा वैदिकवाङ्मयस्य अन्तः प्रविश्य ब्राह्मणेषु आरण्यकेषु सम्यक्तया पठितं भवति, ते कदाचित् वक्तुं शक्नुयुः। अत्र एषः तु एतावदेव कथयति। किं पश्यन्तु, आदित्यवशो अत्र पश्यन्तु कुत्र आसीत् तत्। विद्याधरादयो दशदेवाः योनिः येषां ते देवयोनयः। योनिः नाम एकं एकः प्रकारविशेषः। यथा वयं वदामः खलु, मानवयोनिः, पशुयोनिः, पक्षियोनिः, नाम जीवानाम् एकः जातिविशेषः। अत्र अस्तु। यद्यपि कश्चन अन्यः अपि किमपि कथयति, तस्य तु खण्डनं कृतवान् अस्ति एषः। किं, देवानामेव योनिः नाम उत्पत्तिः, कारणम्, अविभाव्यम् येषाम् इति मुकुटः, कश्चन मुकुटः अपि व्याख्याकारः इति व्याख्यत्, नाम स एवं व्याख्यां कृतवान्। तन्न व्यधिकरणबहुव्रीहि प्रसङ्गात् श्लोकोपक्रमस्थ ग्रन्थविरोधः च। भानुजी दीक्षित महोदयस्य एषा व्याख्या 90% अस्य मुकुटस्य खण्डनम् अस्ति। मुकुटः कश्चन स्यात् विद्वान् अस्तु, परन्तु अ, एषा व्याख्या वस्तुतः विद्वत्सु प्रामाणिकताङ्गता अस्ति। का? भानुजी दीक्षित महोदयेन रचिता सुधा व्याख्या अत्यन्तं प्रसिद्धा अस्ति। तर्हि यथा भवती प्रश्नं कृतवती, तस्य इतोपि अधिक अनुसन्धानदृष्ट्या तु अस्माभिः पौराणिकप्रसङ्गाः अत्र इतोपि ज्ञातव्याः स्युः इति अहं चिन्तयामि महोदय। सद्यः तु एवमेव भाति यत् अ, नाम देवानामेव अंशभूताः एते सन्ति। तर्हि तेषामेव अंशभूताः यदि सन्ति, भानुजी दीक्षितोक्तरीत्या तेषामेव अंशभूताः सन्ति, तर्हि कश्चन अंशः कस्यचित् कदा भवति? यदा तस्मात् उत्पन्नः भवति, न वा? आम्। तदा एव अंशत्वं गम्यते तत्। किञ्चित् एक्स्ट्रा पवर् भवति इति भासते। एतेषां सविधे वा? देवानां तु हा, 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 दैत्याः दे केन् डिसपियर्, हा। अपि च सत्यं। मैजिकल पावर्स अस्ति खलु। भवितुमर्हति, भवितुमर्हति। हा, and then परन्तु मैजिकल पोषन्स भवति, तत् स्वीकृत्य अस्माकं रोगः भवति चेत् समीचीनं भवति, एतत् सर्वम् अस्ति खलु। तत्, परन्तु वस्तुतः अद्यतनकाले अपि एतेषां वयं समन्वयनं कर्तुं शक्नुमः। यथा लोके कश्चन विद्यां
धरति सम्यक्तया विद्यावान् अस्ति सः अपि विद्याधरः भवितुमर्हति। काचित् मेनका उर्वशी इत्यादिवत् सम्यक् सुन्दरी दृश्यते, हम्म। सः सापि अप्सरा भवितुमर्हति। अपि च यक्षशब्दस्य का व्युत्पत्तिः उक्ता आसीत्? यक्षते पूज्यते इति, यक्षः सम्यक्तया तस्य तथा प्रतिष्ठा अस्ति, सः लोके पूज्यमानः, सोऽपि यक्षः भवितुमर्हति। राक्षसाः अपि भवन्ति एव खलु लोके। गानप्रवीणाः पण्डिताः तेऽपि गन्धर्वाः भवितुमर्हन्ति। किन्नराः तु बहवः दृश्यन्ते। मांसभक्षिणः पिशाचाः नररूपेणैव खलु सर्वत्र जायमानाः सन्ति, सन्ति एव खलु लोके। गुह्यकाः अपि सन्ति, सिद्धाः अपि सन्ति, भूताः अपि सन्ति। न प्रकृतसमये अपि अस्य समन्वयनं कर्तुं शक्यते, परन्तु यथा भवती वदति तद्रीत्या अपि समन्वयनम् अस्ति, तदर्थं पौराणिकवाङ्मये अपि एकवारम् अस्माभिः दृष्टिः कर्तव्या स्यात् इत्यपि चिन्तयामि। जी वंशी जी, भवती किमपि वदति? आं महोदय, तत्र किन्नराः तु स्त्रीलिङ्गशब्दः किल, नैव, तस्मात् किन्नरशब्दः पुल्लिङ्गे एव अस्ति। एवं वा? किन्नरा, अस्तु अतः तत्र सर्वे शब्दाः ये सन्ति तस्मात् अनन्तरं ते सर्वे पुल्लिङ्गशब्दाः एव भवन्ति वा तत्र? न न, तदेव अत्र यद्यपि समासः अस्ति प्रथमे, सत्यं। विद्याधराप्सरसो, अप्सर अप्सरो यक्षरक्षो गन्धर्व किन्नर, परन्तु हम्म, समासे अस्ति चेदपि एतेषां भिन्नभिन्नलिङ्गम् अस्ति। गन्धर्वशब्दः किन्नरशब्दश्च पुल्लिङ्गे अस्ति, रक्षसशब्दः नपुंसकलिङ्गे अस्ति, यतः सत्यं। अन्यत्र अस्य लिङ्गं स्पष्टम् उक्तम् अस्ति। यक्षशब्दः पुल्लिङ्गे अस्ति, अप्सरस्य शब्दः अपि स्त्रीलिङ्गे अस्ति, अन्यत्र अस्य चर्चा कृता अस्ति। यदि अत्र भ्रमः जायमानः अस्ति समस्तपदकारणात् कस्य शब्दस्य किं लिङ्गं, तर्हि अन्यत्र एतेन एषा चर्चा गतपाठेऽपि जाता आसीत्। आं सत्यं। अन्यत्र शब्दः शब्दस्य लिङ्गम् उक्तं भवति, ततः अस्माभिः स्पष्टता प्राप्तव्या भवति। परन्तु द्वितीय वाक्ये तत् सर्वे शब्दाः पुल्लिङ्गशब्दाः एव सन्ति किल? आम्, द्वितीयवाक्ये तु पुल्लिङ्गे एव सन्ति। अस्तु, अमी, तत्र अमी नाम एते सर्वेपि। अस्तु, अमी। योनिशब्दस्तु स्त्रीलिङ्गे एव अस्ति, यद्यपि एते सर्वेपि देवयोनयः भवन्ति। एते नाम विद्याधरादयः इति सामान्यतया तत्र पुल्लिङ्गता उक्ता, देवानां योनिः देवयोनिः, अत्र तु स्त्रीलिङ्गता ज्ञातव्या। अस्तु, यद्यपि स्वर्गवर्गः अस्ति तत्र पिशाचस्यापि तत्र चिन्तनं जायते सम्बन्धकारणात्, यतः देवांशभूताः खलु एते, अतः सत्यं सत्यम्। अस्तु महोदय, इति कथयन्ति। धन्यवादः महोदय। एवम्। सम्यक्, तर्हि अद्यतनपाठे अहं चिन्तयामि अग्रिमं श्लोकं पुनः अग्रिमे रविवासरे पश्यामः। अग्रिमरविवासरे निश्चयेन व्यवस्थितरूपेण सूचनां दास्यामि। ह्यः ममेव प्रमादः, सूचनां दातुं न शक्तः। अस्तु, तर्हि मङ्गलं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीराः सर्ष्ये चामृताय च। एवञ्च अमरकोशग्रन्थस्य प्रथमकाण्डस्य स्वर्गवर्गस्य 11 पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे पुनः उपस्थिताः भवामः अग्रिमं श्लोकमादाय। तावता नमः सर्वेभ्यः, भवद्भ्यः